Now I request dignitaries to come forward and light the lamp. त्वं शक्तित्रयात्मकः
आविर्भूतस्य सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो राधपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ जातवेदसे सुनवामसो महराति यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धुन्दुरिताद्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयारभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊर्ध्व पृथ्वी बहुलान उर्वे भवातोकाय तनयाय शय्यो विश्वानि नो दुर्गः जातवेदस्सिन्धुर्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनां रजनाजितकुं सहमानमुग्रमग्निकुं भुवेम परमात् सधस्तात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताद्यग्निः प्रत्रोषितमेभ्यो अध्वरेषु सनाजहोतारभ्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तमेन्द्र विष्णोरनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवेन्द्रो करिहमादयताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिर्महेशाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो
Bye.